ओम श्री गुरुभ्यो नमः। हरिः ओम। अग्ने जायस्वादितिर्नाथेते यं ब्रह्मौदनं पचसि पुत्रका आमा सप्तर्षयो भूताकृतस्ते त्वा आमन्थन्तु प्रजया असहेहा कृणता धूमं रोषणः सखायोद्रो ओघाविता वाचमच्छा अयमग्निः प्रोतनाशाट्सु वीरो येन देवा असहन्तादस्यो न अग्ने जनिष्ठा महते वीर्याय ब्रह्मौदनाय पक्तवे जातवेदः सप्तर्षयो भूताकृतस्ते त्वा आजे जनन्नस्यैरयिं सर्वा वीरन्नियच्छा समिद्धो अग्ने समिधा समिध्यस्व विद्वान् देवान् यज्ञयान् एह वक्षः तेभ्यो हविश्रपयं जातवेद उत्तमन्नाकमधीरोह एमम् त्रेधा भागो निहितो यः पुरा वो देवानां पितॄणां मर्त्यानाम् अंशाञ्जानीध्वं विभाजामि तान् भूयो देवानां स इमां पारयाते अग्ने सहस्वानभिभूरभिदसीनि चोन्युब्जद्विषतः सपत्नान इयं मात्रा अमीयमानामिता च स जातांस्ते बलिहृतः कृणोतु साकं स जातैः पयसा सहैद्युदुब्जैनां महते वीर्याय ऊर्ध्वो नाकस्याधीरोहविष्टपं स्वर्गो लोक इत्येयं वदन्ते इयं मही प्रतिगृह्णातु चर्म पृथिवी देवेषु मनस्यमान अथा गच्छेम सुकृतस्य लोकम् एतौ ग्रावाणौ सयुजा आयुन्धे चर्माणि निर्भिन्यं यजमानाय साधो अवघ्नते निजाहेय इमां प्रतन्यवा ऊर्ध्वं प्रजामुद्भरन्त्युदोहा गृहाणग्रावाणौ सकृतौ वीराहस्ता ते देवा यज्ञिया यज्ञमागुः त्रयो वरायतामां स्वं वृणीषेतास्ते समृद्धिरिहराधयामि इयन्ते एधीतिरिदमुते जनित्रं गृह्णातु त्वामदेतिः शूरापुत्रा परा आपुनीहि य इमां प्रतन्यवोऽस्यैरयिं सर्वा वीरन्नियच्छा उपश्वसे ध्रुवये एसीदता यूयं विवेच्यध्वं यज्ञया सस्तुषैः श्रिया समानान् ते सर्वां स्यामाधस्पदं द्वेषतस्पादयामि परे एहि नारे पुनरेहि क्षिप्रमपां त्वा आगोष्ठोऽध्यारुक्षद्भराय तासां गृह्णीताद्यतमा यज्ञया असन् विभाज्याधीरेतराजहितात् एमा आगुर्योषितः शुम्भमाना उत्तिष्ठनारितवसं रभस्व सुपत्नीपत्या प्रजया प्रजावत्या त्वा आगन्यज्ञः प्रते कुम्भं गृभाय ऊर्जो भागो निहितो यः पुरा वऋषि प्रविष्टाप आभरैताः अयं यज्ञो गातु विन्नाथा वित्प्रजा विदुग्रः पशो विद्वेरविद्वो अस्तो अग्ने चरुर्यज्ञयस्त्वाध्यारुक्षच्छुचिस्तपृष्ठस्तपसा तपैनम् आर्षेया दैवा अभिसङ्गत्या भागमिमं तपिष्ठा ऋतुभिस्तपन्तो
शुद्धाः पूता योषितो यज्ञया इमा आपश्चरुमवा सर्पन्तु शुभ्राः अदुः प्रजां बहुलान् पशून्नः पक्तौ धनस्या सुकृता मेतु लोकम् ब्रह्मणा शुद्धा उत पूता घृतेन सोमस्यांशवस्तण्डूला यज्ञया इमे अपः प्रवेशता प्रते गृह्णातु वश्चरुरिमं पक्त्वा सुकृता आमेतलोकम् उरुः प्रथस्व महतामहिम्ना सहस्रा पृष्ठः सुकृतस्य लोके पितामहाः पितरः प्रजोपजाहं पक्ता पञ्चदशस्ते अस्मे सहस्रा पृष्ठश्च तथा आरो अक्षेतो ब्रह्मोदनो देवायानः स्वर्गः अमुंस्ता आदधामि प्रजया रेषयैनान् बलिहाराय मृडतान्मह्यामेव उदेहि वेदिं प्रजया आवर्धयैनां नुदस्वा रक्षः प्रतारं धेह्येनां श्रिया समानान् ते सर्वान् स्यामाधस्पदं द्वेषतस्पादयामि अभ्यावर्तस्व पशुभिः सहैनां प्रत्यङ्गेनां देवताभिः सहैधि मा त्वा प्रापच्छपथो माभिचारस्वे क्षेत्रे अनमीवा विराजा ऋतेन तष्टा मनसा हितैषा ब्रह्मौदनस्य विहिता वेदेरग्रे अंसद्रीं शुद्धामुपाधेहि नारी तत्रौ ओदनं सा आदय दैवानाम् अदेतेर्हस्तां सृजामेतां द्वितीयां सप्तर्षयो भूतकृतो यामकृण्वन्न सा गात्राणि विदुष्यो ओदनस्य दर्विर्वेद्या मध्ये एनञ्चिनोतो श्रुतं त्वा हव्यमुपासीदन्तु दैवा निःसृप्याग्नेः पुनारेणान् प्रसेदा सोमेन पूतो जठरे एसीद ब्रह्मणा आमार्षेयास्ते मारीशन् प्रासेताराः सोमाराजन् संज्ञानमावपैभ्यः सुब्राह्मणा यत मे त्वोपासीदान ऋषेना श्रेयांस्तपसोधि जातान् ब्रह्मौदने सुहवा आजोहवेमि शुद्धाः पूता योषितो यज्ञया इमा ब्रह्मणां हस्ते एषु पपृथक्सा आदयामि यत्काम इदमभिषिञ्चामि ओहमिन्द्रो मरुत्वान् सददादिदं मे इदं मे ज्योतिरमृतं हिरण्यं पक्वं क्षेत्रात् कामादुघाम एषा इदं धनं निदधे ब्राह्मणेषु कृण्वे पन्थां पितृषु यस्वर्गः अग्नौ तुषानावपजातवे एदसि परः कम्बुकान् अपमृद्धिदूरम् एतं शुश्रुमगृहराजस्य भागमथो विद्मानिर्ऋतेर्भागधेयम् शाम्यतः पचतो विद्धि सुन्वतः पन्थां स्वर्गमधिरोहयैनं येनारोहात् परमापद्या यद्वया उत्तमन्नाकं परमं व्योमा बभ्रेरध्वर्यो मुखमेतद्विमृढ्याज्याय लोकं कृणुहि प्रविद्वान् घृतेन गात्रानो सर्वा विमृढ्य कृण्वे पन्थां पितृषु यस्वर्गः बभ्रे रक्षः समदमावपैभ्यो ब्राह्मणा यत मे त्वोपासेदान
पुरेशिणः प्रथमानाः पुरस्तादार्श्येयास्ते मारेशन् प्रासेताराः आर्श्येयेषु निदध ओदनत्वानाना आर्श्येयाणामप्यस्त्यत्र अग्निर्मे गोप्ता मरुतश्च सर्वे विश्वे देवा अभिरक्षन्तु पक्वम् यज्ञं दुहानं सदमित्प्रपेनं पुमां सन्धेनुं सदनं रयेणां प्रजामृतत्वामुत दीर्घमायो रायश्च पोषैरुपत्वा सदेमा वृषभो ओसि स्वर्गर्षेणाश्येयान् गच्छ सुकृतां लोके सेद तत्र नौ संस्कृतम् समाचेनुष्वानुसम्प्रयाह्यग्ने पथः कल्पय देवायानान् एतैः सुकृतैरनो गच्छेम यज्ञन्नाके तिष्ठन्तमधि सप्तरश्मौ येन देवा ज्योतिषाद्यामुदायन् ब्रह्मोदनं पक्वा सुकृतस्य लोकम् तेन गेष्म सुकृतस्य लोकं स्वरारोहन्तो अभिनाकमुत्तमम् भवा शर्वो मृडतं माभिया आतं भूतपते पशुपते नमो वां प्रतिहितमायतं मा विस्राष्टं मानो हिंसिष्टं द्विपदो मा चतुष्पदः शुने क्रोष्टे माशरे एराणि कर्ता मलिक्लवेभ्यो गृध्रेभ्यो ये च कृष्णा आविश्यवाः मक्षेकास्ते पशुपते वयांसिते विघसे मा वेदन्ता क्रन्दायते प्राणायायाश्च ते भवारोपायः नमस्ते रुद्रकृण्मः सहस्राक्षाय अमर्त्या पुरस्तात्ते नमः कृण्म उत्तरादधरादुता अभिवर्गाद्दिवस्पर्यन्तरिक्षाय ते नमः मुखायते पशुपते यानि चक्षुंसिते भवा त्वचे रूपाय सन्दृशे प्रतेचेनायते नमः अङ्गेभ्यस्त उदराय जिह्वाय आस्यायते दद्भ्यो गन्धाय ते नमः अस्त्रानीलाशिखण्डेन सहस्राक्षेण वाजिना रुद्रेण अर्धकघातिना ते नामा समारामहे स नो भावः परिवृणक्तु विश्वता आपा इवाग्निः परिवृणक्तु नो भवः मानोभिमांस्तनमो अस्त्वस्मै चतुर्नमो अष्टाकृत्वो भवाय दशकृत्वः पशुपते नमस्ते तवे मे पञ्च पशवो विभक्ता गावो अश्वाः पुरुषा अजावयाः तव चतस्रः प्रदिशस्तवाद्यौस्तव पृथिवी तवेदमुग्रोर्वा आन्तरिक्षं तवेदं सर्वमात्मन्वद्यत्प्राणत्पृथिवी मनो उरुः कोशो वसुधानस्तवायं यस्मिन्नेमा विश्वा भुवनान्यन्तः स नो मृडपशुपते नमस्ते परः क्रोष्टारो अभिभाश्वानः परो यन्त्वघरुदो विकेश्याः धनुर्बिभर्षे हरेतं हिरण्ययं सहस्रघ्निशतवदं शिखण्डिन् रुद्रस्येषुश्चरति देवहेतुस्तस्यै नमो यतमस्यां दिशे एतः यो ओभियातो निलयते त्वां रुद्र निचिकेर्ष्यते पश्चादनुप्रयुङ्क्षेतं विद्धस्य पदनीरेव भव रुद्रौ सयुजा संविधाना उभाभुग्रौ चरतो वीर्याय ताभ्यां नमो यतमस्यां दिशे एतः
नमस्ते स्वायते नमो अस्तु परायते नमस्ते रुद्रतिष्ठता आसेनायोतते नमः नमः सायं प्रातर्नमो रात्र्या नमो दिवा भवाय च शर्वाय चोभाभ्यामकरं नमः सहस्राक्षमातिपश्यं पुरस्ताद्रुद्रमस्यन्तं बहुधा वेपश्चितं मोपाराम जिह्वये यामानं श्यावाश्वं कृष्णमसेतं गृणन्तं भीमं रथं केशिनः पादयन्तं पूर्वे प्रतेमो नमो अस्त्वस्मै मानोभिस्रामत्यं देवहेतिं मानः कृतः पशुपते नमस्ते अन्यत्रास्मद्दिव्यां शाखां विधूनो मानो हिंसेरधेनो ब्रूहि परेणो वृन्धे मा क्रोधः मा त्वया समारामहे मानो गोषो पुरुषेषु मा क्रोधो नो अजाविषो अन्यत्रोऽग्रा विवर्तयापि या आरोणां प्रजां जहे यस्य तक्माकाशे काहेतिरेकमश्वस्येव वृषणः क्रन्दा एते अभिपूर्वं निर्णयते नमो अस्त्वस्मै योऽन्तरिक्षे तिष्ठति विष्टभीतो यज्वनः प्रवृणन्दे एव पेयोन तस्मै नमो दशभिश्चक्वारेभिः तुभ्यामारण्याः पशवो मृगावने हिता हंसास्सु पर्णाश्च को नावयांसे तव यक्षं पशुपते अप्स्वा आन्तस्तुभ्यं क्षरन्ति दिव्या आपो अवृधे शिंशुमारा अजगराः पुरेकया अजशामत्स्या अरजसा एभ्यो अस्यासे न ते दूरन्नपरिष्ठास्ते ते भव सद्यः सर्वान् परे पश्यसे भूमिं पूर्वस्माद्धंस्युत्तरस्मिन् समुद्रे मानो रुद्रतक्मनामा विषेणामा नः संस्रादिव्येनाग्निना अन्यत्रास्मद्विद्युतं पातयेताम् भवो दिवो भव एषे पृथिव्या भव आपप्र उर्वा आन्तरिक्षं तस्मै नमो यतमस्यां दिशेतः भवाराजन्यजमानाय मृडपशूनां हि पशुपतिर्बभूथ यः श्रद्दधाते सन्ते देवा इति चतुष्पदे द्विपदे एस्य मृडा मानो महान्तमुतमानो अर्भकन्मानो वहन्तमुतमानो वक्ष्यतः मानो हिंसेः पितरं मातरं च स्वां तन्वं रुद्रमारेरिषो नः रुद्रस्य एलबकारेभ्यो संसूक्तगिलेभ्यः इदं महास्येभ्यश्वभ्यो अकरन्नमः नमस्ते घोषिणीभ्यो नमस्ते केशिनीभ्यः नमो नमस्कृताभ्यो नमः सम्भुञ्जतेभ्यः नमस्ते देवासेनाभ्यस्वस्ति नो अभयञ्चनः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।